श्रीगोपाल सहस्रनाम स्तोत्रम्। पार्वती उवाच कैलासशिखरे रम्ये गौरी पृच्छति शङ्करम् ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः। त्वमेव पूज्यसे लोकैर्ब्रह्म विष्णुसुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर। आश्चर्यमिदमत्यन्तं जायते मम शंकर तत्प्राणेश महाप्राज्ञा संशयं छिन्दि शंकर। श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यातिरहस्यं च यत् पृच्छसि वरानने। स्त्री स्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयत्नतः। दत्ते च सिद्धिहानिः स्यात् तस्मात् यत्नेन गोपयेत्। इदं रहस्यं परमं पुरुषार्थप्रदायकम्। धनरत्नौघमाणिक्य तुरङ्गमगजादिकं ददाति स्मरणादेव महामोक्ष्यप्रदायकम्। तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्व बहिता प्रिये। जोऽसौ निरञ्जनो देवः चित्स्वरूपी जनार्दनः। संसारसागरोत्तार कारणाय सदा नृणां श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति। ततो लोका मोहामूढा विष्णुभक्ति विवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः। निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावन विहाराय गोपालं रूपमुद्वहन्। मुरलीवादनाधारी राधायै प्रीतिमावहन्। अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः। श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी। द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः। ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी। जातो वन्यां मुकुन्दोऽपि मुरली वेदरेचिका। तया सार्धं वचः कृत्वा ततो जातो महीतले।
संसार सार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनम् गौरी तेजो विनायस्तु श्याम तेजः समर्चये जपेद्वा ध्यायते वापि स भवेत् पातकी शिवे स ब्रह्मः सुरापि च स्वर्णस्तेयी च पञ्चमः एतैर्दोषैर्विलिप्येत तेजो भेदान् महेश्वरी तस्मात् ज्योतिरबुद्वेधा राधा माधव रूपकम् तस्मादिदं महादेवी गोपालेनैव भासितम् दुर्वाससो मुनिर्मोहे कार्तिक्यां रासमण्डले ततः पृष्ठवती राधा सन्देहं भेदमात्मनः निरञ्जनात् समुत्पन्नं मयाधीतं जगन्मयी श्रीकृष्णेन ततः प्रोक्तम् राधायै नारदाय च ततो नारदतः सर्वं विरला वैष्णवास्तथा कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः सठाय कृपणायाथ दम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्माज्जत्नेन गोपयेत्। ॐ अस्य श्रीगोपाल सहस्रनाम स्तोत्रमन्त्रस्य श्रीनारद ऋषिः अनुष्टुप्-छन्दः श्रीगोपालो देवता कामो बीजं माया शक्तिः चन्द्रः कीलकम् श्रीकृष्ण चन्द्र भक्तिरूप फल प्राप्तये श्रीगोपाल सहस्रनाम पाठे विनियोगः ध्यानम्। कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कंकणम् सर्वांगे हरिचन्दनं सुललितम् कंठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरं
सुन्दरम् गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतम् गोविन्दं कलवेणुवादनपरम् दिव्याङ्गभूषं भजे। ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुः भर्ता हर्ता वाराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः सर्वरीप्रियकारकः कमलामुखलोलाख्यः पुण्डरीकशुभावः दुर्वासः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नन्दादि गोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामिकामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हळिदुर्दममर्दनः सहस्राख्यपुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलाराति प्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवतीरमणो राम चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियः पतिः सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः
राधा राधयितो राधि राधा चित्त प्रमोदकः राधारति सुखोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्भोज षट्पदः राधा लिंगन सम्मोह राधा नर्तन कौतुकः राधा संजात संप्रीति राधा काम फल प्रदः वृंदापति कोशनिधि कोकशोक विनाशकः चंद्रापति चंद्रपति चंड कोदंड भंजनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः कश्यपिः करुणानिधिः कोलाहलो हळिहाळि हेळि हळधर प्रियः राधा मुखाब्जमार्तण्डो भास्करो रविजो विधुः विधिर्विधाता वरुणो वारुणो वारुणी प्रियः रोहिणी हृदयानंदी वसुदेवात्मजो बली नीलांबरो रौहिणेयो जरासंध बधो मलः नागो नवाम्भो विरुदो विरहा वरदो बली गोपथो विजयी विद्वान् शिपिविष्टः सनातनः परशुराम वचोग्राही वरग्राही शृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधि विघातकः द्वारका वासतत्त्वज्ञो हुतासन वरप्रदः यमुना वेग संहारी नीलांबरधरः प्रभुः विभुः सरासनो धन्ये गणेशो गणनायकः लक्ष्मणो लक्ष्मणो लक्ष्यो रक्ष्यो वंश विनाशनः वामनो वामनी भूतो वमनो वामनारूहः यशोदानन्दनः कर्ता जमलार्जुन मुक्तिदः उलोखली महामानी दामबद्धा होई समी भक्तानुकारी भगवान केशवो चलधारकः केशिहा मधुवाह मोही वृषासुर विघातकः अघासुर विनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान कंस मृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कंदर्प कोटिलावण्य चंद्रकोटि सुशीतलः रविकोटि प्रतीकाशो वायुकोटि महाबलः ब्रह्मा ब्रह्मांडकर्ता च कमला वांछित प्रदः कमला कमलाख्यश्च कमला मुखलोलुपः
कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारिः सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधीपकुलध्वंसी विभीषण वरप्रदः सीतानन्दकरो रामो वीरो वारिधि बन्धनः खरदूषण संहारी सकेत पुरवासनः चन्द्रावली पतिः कूलः केशी कंस वधो मरः माधवो मधुआ माध्वी माध्वी को माधवो मधुः मुञ्जाटवी गाहमानो धेनुकारिर्धरात्मजः वंशीवट बिहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवन शंखः तृणावर्तकथाकारी वृषभानो सुतापतिः राधा प्राणसमो राधा वदनाब्जमधुव्रतः गोपीरञ्जन दैवज्ञो लीला कमलपूजितः क्रीडा कमलसन्दोः गोपीका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गिरङ्गमहीरुहः कामः कामारी भक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्म साक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषिताः गणानां त्राणकर्ता च गणेशो ग्रहिणो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृत जगत्त्रयः जादवेन्द्रो द्वारकेन्द्रो मथुरा वल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च कश्यपस्य वरप्रदाः शङ्खचूडवधोद्दामो गोपीरक्षण तत्पराः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनसखो विराधो वधकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भ्रामो भामको भ्रामको हरिः सरलः शश्वतो वीरो यदुवंशे शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदाम शोभाढ्यो जालंधर विनाशनः
शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहावह्निश्च बाणवो बडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लता गुळुमश्च गोपतिः गंगा च जमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा ताप्ती गण्डकी सरजुस्तथा राजसस्तामसः सत्त्वी सर्वांगी सर्वलोचना सुधामयोऽमृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः सचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवो रावो बालो बाल बलाहकः शिवो रुद्रो नलो नीलो लांगली लांगलाश्रयः पारदः पावनो हंसो हंसारूढ़ो जगत्पतिः मोहिनी मोहनो माई महामाई महामखी वृषो वृषा कपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमण सुंदरः द्वादशारण्य संभोगी शेषनाग फणालयः कामः श्यामः सुखः श्रीदः श्रीपतिः श्रीनिधिः कृतिः हरिहरो नरो नारो नरोत्तमः सुप्रियः गोपाली चित्तहर्ता च कर्ता संसार तारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनिवनाध्यक्ष्यो महावन्द्यो महामुनिः स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धिनी वर्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भरता सम्बकुष्ठ विनाशनः रुक्मिणी हरणः प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वहस्रेयसं शिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभः शास्ता
प्रशास्ता मेघनादः ब्रह्मण्य देवो दीनानामुद्धारकरणक्षमः कृष्णः कमलपत्राख्यः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादिमादनकः किळी मिळी गिळी गोळी गोळो गोळाळयो गुळी गुग्गुळी मारकी साक्षी बट्टः पिप्पळकः कृती म्लेच्छः काळहर्ता च यशोदायस एव च अच्युतः केशवो विष्णोः हरिः सत्यो जनार्दनः हंसो नारायणो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोऽब्धिरकुपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायण प्रवर्तकः द्यौर्दिवो दिवसो दिव्यो भव्यो भावी भयापहः पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्भी गर्भितलोचनाः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमारिर्जमनो जामी जाम विधायकः वंशुली पांशुः पाण्डुरर्जुन वल्लभः ललिता चन्द्रिका माळी माळाम्बुजाश्रयः अम्बुजाख्यो महाजख्यो दक्षश्चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारो बदराश्रयः बदरी वनसम्प्रीतो व्यासः सत्यवती सुतः अमरारिर्निहन्ता च सुधा सिन्धुर्विधोदयः चन्द्रो रविः शिवः सूळि चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकी सुतः श्रीपतिः पुण्डरीकाख्यः पद्मनाभो जगत्पतिः वासुदेवो अप्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदा वत्सलो हरिः शिवः संकर्षणः शम्भुर्
भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाण नायको नित्यो नीलजीमुतसन्निभः कलाख्यश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासो वासुदेव प्रियात्मजः नन्दगोपकुमारार्ज्यो नवनीतासनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः सार्ङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः सौरिर्वेणुवाद्यविशारदः तृणावर्तन्तको भीमो साहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंघातः उत्तरारीर्नुकेसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो अप्रतर्क्य स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमे आत्मा चन्द्रशेखर पूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथ सौन्दर्यो जगन्मोहन विग्रहः मन्दस्मिततमो गोपो गोपिका परिवेष्टितः फुल्लारविन्दनयन चाणुरन्ध्रनिषूदनः इन्दीवरदलश्यामो बहिर्बर्हावतंसकः मुरलीनिन्नदाल्हादो दिव्यमल्याम्बराश्रयः शुकपोलयुगः शुभ्रो जुगलः सुललाटकः कम्बुग्रीवो विशालाख्यो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रो निबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादजुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथ वैभवः गोपनारी प्रियो दन्तो गोपीवस्त्रापहारकः शृङ्गारमूर्ति श्रीधाम तारको मूलकारणम् सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्य भीकरश्चेन्दुशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो जादवेन्द्रो जगन्नुतः रुक्मिणी रमणः सत्य भामा जाम्बवती प्रियः
मित्रबिन्दानाग्नजिति लक्ष्मणा समुपासिताः सुधाकरकुले जातो नन्तप्रबलविक्रमाः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासुरीयसुतानाथो लीलामानुषविग्रहाः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वेद्य ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा अर्थत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्य गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी बाणबाहो विखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथिः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथो जयी अव्याहत बलीश्वर्य सम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षत्रज्ञो ज्ञानदायकः योगी हृत्पङ्कजावासो योगमाया समन्वितः नादबिन्दुकलातीतः चतुर्वर्गा फलप्रदः सुषुम्ना मार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राण साक्षिचेतः प्रसादकः सूक्ष्मः सर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको अव्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्य सर्वधर्मज्ञः सन्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राख्यः सहस्रपाद समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वभावज्ञो गोपिकाप्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः विवार्चितो जगन्नाथः
श्रीवैकुण्ठपुराधिपः पूर्णानंद घनीभूत गोपवेशधरो हरिः कलापकुसुम श्यामः कोमलः शान्तविग्रहः गोपाङ्गनावृतो नन्तो वृन्दावन समाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडा समासक्तो नवनीतस्य तस्कराः गोपालकामिनी जार चौरजार शिखामणिः परं ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटि महामंत्र शेखरो देवशेखरः विज्ञान ज्ञान संधान तेजोराशिर्जगत्पतिः भक्तलोक प्रसन्नात्मा भक्तमन्दार विग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनः पूज्य भक्तलोका शिवङ्करः भक्ताभीष्टप्रदः सर्व भक्ताघो घनिकृन्तनः अपार करुणा सिन्धोर् भगवान् भक्त तत्परः इति श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रम् संपूर्णम्।